పరమ పావనమైన ప్రసన్నాంజనేయ స్వామి దేవాలయం గణేష్ నగర్ కరీంనగర్లో అస్మద్ గురువరేణ్యులు శ్రీ శాస్త్రుల విశ్వనాథ శాస్త్రి గారి శత జయంతి మహోత్సవాలను పురస్కరించుకొని 4వ వేదిక అయిన ఈ వేదిక నుండి ఇప్పుడు కార్యక్రమాలు ప్రారంభం కాబోతున్నాయి. మొదటిసారి వారి జన్మస్థానమైనటువంటి శివంపేట గ్రామంలో అత్యంత వైభవంగా శత జయంతి ఉత్సవాలను ఆరంభం చేసుకొని రెండవదైనటువంటి కార్యక్రమం శత జయంతి మహోత్సవ కార్యక్రమము అస్మద్ గురువరేణ్యులు ప్రాతస్మరణీయులు శ్రీ బ్రహ్మానంద తీర్థ యతివర్యుల సంకల్పమైనటువంటి కాశీ బ్రహ్మస్వ భవనంలో రెండవ కార్యక్రమాన్ని నిర్వహించుకొని మూడవది ఇందూరు గ్రామంలో ఉన్నటువంటి శిష్యవర్గము చేత ఏర్పాటు చేసినటువంటి శత జయంతి మహోత్సవాలను నిర్విఘ్నంగా చేసుకొని మూడవ శత జయంతి మహోత్సవాది కార్యక్రమాలు ఈనాడు మన కరీంనగర్లో ప్రసన్నాంజనేయ స్వామి దేవాలయ ప్రాంగణంలో చేసుకుంటున్నాము. ఇదొక సౌభాగ్య విశేషం. గురుచరణుల యొక్క పరిపూర్ణ అనుగ్రహ కటాక్షాలు మనందరిపైన సదా సర్వకాలాలు ఉండాలి అని వారి చరణాలకు సాష్టాంగ ప్రణామాలను సమర్పించుకుంటూ మా శాస్త్రి గారి సంకల్పమైనటువంటి వేదశాస్త్ర పరిరక్షణ, వేదశాస్త్రపూర్వక ధర్మాచరణ, లోక కళ్యాణం కోసమే చేసే అనేక కార్యక్రమాలు వాటన్నిటినీ దృష్టిలో ఉంచుకొని వారి లక్ష్యభూతమైనటువంటి వేదధర్మ సంస్థాపనలో భాగంగా వేద పాఠశాల నిర్మాణమై అందులో అధ్యయనం చేసినటువంటి విద్యార్థి బృందం అంతా కూడా ఈనాడు అనేక ప్రాంతాల్లో విద్వాంసులుగా చలామణి అవుతూ ఈనాడు ధర్మ సంస్థాపన చేస్తున్నారు. అటువంటి సుశిక్షితులైనటువంటి ఆ విద్యార్థి బృందం అంతా కూడా ఈనాడు మన కరీంనగర్కు ఏం చేస్తున్నారు. అందరికన్నా మా పెద్ద అన్నయ్య శివంపేట వాస్తవ్యులు सहनो भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांतिः। महाहरिः ओम सृजयदसतपोदप्यदस सर्पानसृजतसोगामयद प्रजा सृजयदसद्वितीयमदप्यदस वयागुस्य सृजतसोगा प्रजा सृजयदस तृतीयमदप्यदस एतन्दे पश्यत्तमवदत्ततो वै स प्रजा असृजत यत्तपस्तप्त्वादीक्षितवा प्रजा एव तद्यजमानसृजते दीक्षितो मेध्यं पश्यत्यपास्माद्दीक्षाक्रामति नीलमस्यबद्धं मनो दरिद्रं चक्षुःसूर्यो ज्योतिषाकुश्रेष्ठो दीक्षे मामाहासेरित्याहनास्माद्दीक्षापक्रामति नास्यनि व्येति यद्वैदीक्षितमभिवर्षति दिव्यापोषान्ता ओजो बलं दीक्षान्तपोऽसि निर्घन्त्युन्दतेर्बलं दत्तोजो दत्तबलं
दीक्षां मातपो निर्वधिष्ठेत्याहितदेव सर्वमात्मन् दत्तेनास्योजो बलन्न दीक्षान्न तपो निर्घ्नन्त्यग्निर् देवतासोऽस्मादेतरिहितिर इव यरिः यातितमीश्वरगुं रक्षागुं सिहन्तोः भद्रादभिश्रेयः प्रेहि बृहस्पतिः पुर एताते अस्त्वित्याह ब्रह्म वै देवानां बृहस्पतिस्तमेवान्वारपते स सम्पालयत्येतमगन्वदे वयजनं पृथिव्या इत्याह देवयजनगह्ये च पृथिव्या आगच्छति यो यजते विश्वे देवाय इत्याह विश्वे ह्येतद्देवा जोषयन्ते यद्ब्राह्मणा रक्षामाभ्या यजुषा सन्तरन्त इत्याह रक्षामाभ्या एष ते गायत्रो भाग इति मे सोमाय ब्रूता देशते त्रेष्ठभोजागतो भाग इति मे सोमाय ब्रूताच्छन्दो मानागुं साम्राज्यं गच्छेति मे सोमाय ब्रूताद्यो वै सोमगुं राजानगुं साम्राज्यं लोकं गमयित्वा क्रीणाति गच्छति स्वानागुं साम्राज्यं छन्दागुंसि खलु वै सोमस्य साम्राज्यो लोकः पुरस्तात् सोमस्य क्रयादेवमभिमन्त्रयेत साम्राज्यमेवैनं लोकं गमयित्वा क्रीणाति गच्छति स्वानागुं साम्राज्यं यो वेदानो नप्तस्य प्रतिष्ठां वेद प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति न प्राश्नन्ति न जुह्वत्यथक्वदानो नप्तं प्रतिष्ठतीति प्रजापतो मनसीति ब्रूयात् त्रिरवजिघ्रेत् प्रजापतौ त्वा मनसि जुहोमि केशा वेदानो नप्तस्य प्रतिष्ठाय एवं वेद प्रत्येव तिष्ठति यो वाध्वर्यो प्रतिष्ठां वेद प्रत्येव तिष्ठति यतो मन्येतानभिक्रम्य होष्यामीति तत्तिष्ठन्नाश्रावये देशावाध्वर्यो प्रतिष्ठाय एवं वेद प्रत्येव तिष्ठति यदभिक्रम्य जुहुयात् प्रतिष्ठाय तस्मात् समानप्रतिष्ठदाहोतव्यं प्रतिष्ठित्यैयो वाध्वर्यो स्वं वेद स्ववानेव भवति सृग्वा अस्य स्वं वायुव्यमस्य स्वं चमसोऽस्यैवं वाचमसं वाणन्वारभ्याश्रावयेत् स्वादियात् तस्मादन्वारभ्याश्राव्यग्स्वादेव नैति यो वै सोममप्रतिष्ठाप्य स्तोत्रमुपाकरोत्यप्रतिष्ठितः सोमो भवत्यप्रतिष्ठितस्तोमो प्रतिष्ठितान्युक्तान्यप्रतिष्ठितो यजमानो प्रतिष्ठितो ध्वर्यर्वायव्यं वै सोमस्य प्रतिष्ठा चमसोऽस्य प्रतिष्ठा सोमस्तोमस्य स्तोम उक्तानाङ्ग्रहं वा गृहीत्वा चमसं वोन्नीयस्तोत्रमुपागृह्यात् प्रत्येव सोमग्रस्थापयति प्रतिस्तोमं प्रत्युक्तानि प्रतियजमानस्तिष्ठति प्रत्यध्वर्युः यज्ञं वा एतत् संभरन्ति यत्सोमक्रयण्ये पदं यज्ञमुखगुमविद्धाने विद्धाने प्राची प्रवर्तये युस्तर्हि तेनाक्षमुपान्यात् यज्ञमुख एव यज्ञमनुसन्तनोति प्राञ्चमग्निं प्रहरन्त्युत्पत्नीमानयन्त्यन्वनागुंसि प्रवर्तयन्त्यथवा श्रीसधिष्णियो हीयते सोमध्यायति स ईश्वरो रुद्रो भूत्वा प्रजां पशो यजमानस्य शमयितोर्यदि पशुमाप्रीतमुदञ्चन्वयन्ति तर्हि तस्य पशुश्रवणगुहरेत्तेनैवैनं भागिनं करोति यजमानो वा हवनीयो यजमानं वा एतद्विकर्षन्ते यदा हवनीया पशुश्रवणगुहरन्ति समैव स्यान्निर्मन्थ्यं वा कुर्यात् यजमानस्य सात्मत्वा यदि पशोरवदानुन्नश्चेदाद्यस्य प्रत्याख्यायमवध्येत् सैव ततः प्रायश्चित्तिर्ये पशुं विमध्नीरणीयस्तान् कामयेतार्तिमार्च्छेयुरिति कुविदङ्गेति नमो वृत्तिमत्यच्चाग्नेऽग्रे जुहुयान्नमो वृत्तिमेवैषां वृन्ते ताजगार्तिमार्च्छन्ति प्रजापतेर्जायमानाः प्रजाजाताश्च या इमाः तस्मै प्रतिप्रवेदय चिकित्वागुम् अनुमन्यताम्
इमं पशुं पशुपते ते अद्य भद्राम्यग्ने सुकृतस्य मध्ये अनुमन्यस्व सुयजायजामजुष्टं देवानामिदमस्तु हव्यम् प्रजानन्तः प्रतिगृह्णन्ति पूर्वे प्राणमङ्गेभ्यः पर्याचरन्तम् स्वर्गैयाहि पतिभिर्देवयानैरोजधीषु प्रतिष्ठा शरीरैः येषामीशे पशुपतिः पशूनां चतुष्पदामुदशद्विपदाम् निःश्रीतो हि यज्ञियम् भागमेतुरायस्पोषाय जमानस्य सन्तो ये बध्यमानमनुबध्यमाना अभ्येक्षन्त मनसा चक्षुषा च अग्निस्तागो अग्रे प्रमुमोक्तुदेव प्रजापतिः प्रजया संविधानः यारण्या पशवो विश्वरूपा विरूपाः सन्तो बहुधैकरूपाः वायुस्तागो अग्रे प्रमुमोक्तुदेव प्रजापतिः प्रजया संविधानः प्रमुञ्चमाना भुवनस्य रेतो गातुं धत्त यजमानाय देवाः उपाकृतको यजमानै यदस्थात् जीवन् देवानामप्येदुपादः नाना प्राणो यजमानस्य पशुना यज्ञो देवेभिः सह देवयानः जीवन् देवानामप्येदुपाधः सत्याः सन्तु यजमानस्य कामाः यत्पशुर्मायुमकृतोरो वा पद्भिराहते अग्निर्मा तस्मादेन सो विश्वान्मुञ्चत्वगोहसः शमितार उपेतन यज्ञम् देवेभिरिन्वितम् पाशात् पशुं प्रमुञ्च बन्धाद्यज्ञपतिम् परि अदितिः पाशम् प्रमुमोक्त्वेतन्नमः पशुभ्यः पशुपतये करोमि अरातीयन्तमधरम् कृणोमि यम् विश्वस्तस्मिन् प्रतिमुञ्चामि पाशम् त्वामुदेदधिरे हव्यवाहगोषुतम् कर्तारमुदयज्ञियम् च अग्ने सदक्षस्वतनुभिः भूत्वादहव्या जातवेदो जुषस्व जातवेदो वपया गच्छ देवान् त्वम् विहोता प्रथमो बभूव घृतेन त्वम् तन्वो वर्धयस्व स्वाहा घृतमो हविरदन्तु देवाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा प्राजापत्या वै पशवस्तेषागो रुद्रोऽधिपतिर्यदेताभ्यामुपकरोति ताभ्यामेवैनम् प्रतिप्रोच्यालभत आत्मनो नाव्रस्कायद्वाभ्यामुपकरोति द्विवाद्यजमानः प्रतिष्ठित्या उपाकृत्य पञ्चजहोति पाङ्क्ताः पशवः पशूनेवावरुन्धे भृत्यमेवा एष नीयते यत्पशुस्तैर्यजन्मारभेद प्रमायुको यजमानस्यान्नाना प्राणो यजमानस्य पशुनेत्याहव्यावृत्यै यत्पशुर्मायुमकृते जुहोति शान्त्यै शमितार उपेतनेत्याह यथा यजुरेवैतद्वपायां वा क्रियमाणायामग्नेर्मेधोपक्रामति त्वामुदेदधिरे हव्यवाहमिति वपामभिजुहोत्यग्नेरेव मेधमवरुन्धेथो दत्त्वाय पुरस्तात् स्वाहा कृतयो वा अन्ये देव उपरिष्टा स्वाहा कृतयोऽन्ये स्वाहा देवेभ्यो देवेभ्यः स्वाहेत्यभितो वपाञ्जोदितानेवोभयान् प्रीणाति यो वा यथा देवतं यज्ञमुपचरत्या देवताभ्यो वृष्यते पापीयान् भवति यो यथा देवतन्न देवताभ्या वृष्यते वसीयान् भवत्याग्नेयर्चाग्नेत्रमभिवृषे द्वैष्णव्याविर्धानमाग्नेयाः शुचो वायव्यया वायव्यान्येन्द्रिया सतो यथा देवतमेव यज्ञमुपचरति देवताभ्यावृष्य देवसीयान् भवति युनज्मिते पृथिवीं ज्योतिषा सह युनज्मि वायुमन्तरिक्षेण ते सह युनज्मि वाचको सह सूर्येण ते युनज्मि तिस्रो विवृतः सूर्यस्य ते
अग्निर्देवता गायत्री छन्द उपागुंशोः पात्रमसि सोमो देवता त्रिष्टुच्छन्दोऽन्तर्यामस्य पात्रमसीन्द्रो देवता जगति छन्द इन्द्रवायुवोः पात्रमसि बृहस्पतिर्देवता नृष्टुच्छन्दो वरुणयोः पात्रमस्यश्विनो देवता पङ्क्तिश्छन्दोऽश्विनोः पात्रमसि सूर्यो देवता बृहति छन्दः शुक्रस्य पात्रमसि चन्द्रमा देवता सतो बृहति छन्दो मन्थिरः पात्रमसि विश्वे देवा देवतोऽग्निः छन्द आग्रेणस्य पात्रमसीन्द्रो देवता ककुच्छन्द उक्थानां पात्रमसि पृथिवी देवता विराट् छन्दो ध्रुवस्य पात्रमसि इष्टर्गो वाध्वर्युर्यजमानस्येष्टर्गः खलु वै पूर्वोष्टुः यदा सन्न्यान्मामन्त्रात् पाहि कस्याश्चिदभिषस्या इति पुरा प्रातरनुवाकाज्जुहुयादात्मन एव तदध्वर्युः पुरस्ताच्छर्मणर्चे संवेशाय त्वोपवेशाय त्वा गायत्र्या स्पृष्टभो जगत्याभिभूते स्वाहा प्राणापानो वृक्षोर्मापातं प्राणापानो मामाहासृष्टं देवता सुवाहेते प्राणापानयोर्व्यायच्छन्ते येषागुं सोमः समृच्छते संवेशाय त्वोपवेशाय त्वेत्याह छन्दागुंसि वै संवेश उपवेशच्छन्दोभिरेवास्य छन्दागुंसि वृन्ते प्रेते त्याज्यानि भवन्त्यभिजित्यै मरुत्वते प्रतिपदो विजित्या उभे बृहद्रथन्तरे भवत इयं वा वरथन्तरमसो बृहदाभ्यामेवैनमन्तरे यज्ञवा वरथन्तरघुष्व बृहद्याश्वा देवैनमन्तरेति भूतं वा वरथन्तरं भविष्यत् बृहद्भूता चैवैनं भविष्यतश्चान्तरेति परिमितं वा वरथन्तरमपरिमितं बृहत्परिमिता चैवैनमपरिमिताच्चान्तरेति विश्वामित्रजमदग्ने वसिष्ठेना स्पर्धेतागुंस एतज्जमदग्निर्विहव्यगुंशस्ते तद्वैवसिष्ठस्येन्द्रियं वीर्यमवृङ्गयद्विहव्यगुंशस्य त इन्द्रियमेव तद्वीर्यं यजमानो भ्रातृव्यस्य वृन्ते यस्य भूयागुंसो यज्ञकृतवैत्याहुः स देवता वृन्त इति यद्यग्निष्टोमः सोमः परस्तात् स्यादुख्यं कुर्वेत यद्युख्यः स्यादतिरात्रं कुर्वेत यज्ञक्रतुभिरेवास्य देवता वृन्ते वसीयान् भवति निग्राभ्यास्तदेव श्रुत आयुर्मे दर्पयत प्राणं मे दर्पयत पानं मे दर्पयत व्यानं मे दर्पयत चक्षुर्मे दर्पयत श्रोत्रं मे दर्पयत मनो मे दर्पयत वाचं मे दर्पयत आत्मानं मे दर्पयत अङ्गानि मे दर्पयत प्रजां मे दर्पयत पशून् मे दर्पयत गृहान् मे दर्पयत गणान् मे दर्पयत सर्वगणं मा दर्पयत स्कन्दति स ईश्वर इन्द्रियं वीर्यं प्रजां पशून् यजमानस्य निरहन्तोस्तमभिमन्त्रयेतामास्कान् सह प्रजया सह राजस्पो नेन्द्रियं मे वीर्यं मा निर्वधीरित्याशिषमेवैतामाशा इन्द्रियस्य वीर्यस्य प्रजाये पशूनामनिर्घाताय द्रप्सश्च स्कन्दपृथिवी मरुद्यामिमं च योनिमनुयश्च पूर्वः तुतीयो निमनुसञ्चरन्तं द्रप्सञ्जुहोम्यनु सप्तहोत्रा यो वै देवाना मनुष्य यशसेन देव यशस्येव देवेषु भवति मनुष्य यशसे मनुष्येषु यान् प्राचीनमाग्रय ग्रहान् गृह्णीयात्तानुपाकुंश गृह्णीयाद्यानोर्ध्वागुस्तानुभब्धिमतो देवानेव तद्देव यशसेन मनुष्यान् मनुष्य यशसेन देव यशस्येव देवेषु भवति मनुष्य श्वग्निव्रातः सवने पात्वस्मान् वैश्वानरो महिना विश्वशम्भो स नः पावको द्रविणं ददातु
सह भक्षास्याम विश्वे देवा मरुत इन्द्रो अस्मानस्मिन् द्वितीये सवनेन जह्युः अप इदं तृतीयकं सवनं कवीनामृतेन ये च मसमेरयन्ता ते सौधन्वनाः सुवरानशानाः स्विष्टिन्नो अभिवसीयो नयन्तो आयतनवतीर्वा अन्या आहुतयो हूयन्ते नायतना अन्याया आघारवतीस्ता तनवतीर्या सौम्यास्ता अनायतना एन्द्रवायवमादायाघारमाघारये तद्व न्योयमस्तु देवा ओषधीभ्यः पशवे नो जनाय विश्वस्मै भूतायाश्वरोऽपिन्वस्वकृतवद्देव सोमेति सौम्या एतदाहुतेरायतनवते करोत्यायतनवान् भवति य एवं वेदादोद्या वा पृथिवी एव कृतेन व्यनत्तिते व्युक्ते उपजीवनीये भवत उपजीवनीयो भवति य एवं वेदैषते रुद्रभागोऽयं गिरया चतास्तञ्जुषस्व विदीर्घौ पत्यगो राजस्पोषगो सुवीर्यगो संवत्सरीणानुस्वस्तिं मनोपुत्रेभ्यो दायं यभजत्सनाभानेदिष्टं ब्रह्मचर्यं वसन्तन् निरभजत्स आगच्छत्सो वेत्कथा मा निरभागिति नत्वा निरभाक्षमित्यब्रवीदङ्गिरस इमे पशुवस्त्वागुस्ते दास्यन्ते तदेभ्यो ब्रवीते स्वर्गल्लोकयन्तो येषां पशवः सन्तानस्मादुस्तं पशुभिर्चरन्तो यज्ञवास्तो रुद्रागच्छत्सो ब्रवीन् मम वा इमे पशव इत्यतुर्वै मह्यमिमान्यब्रवीन् न वै तस्य तैषदैत्यब्रवीत् यज्ञवास्तो हीयते मम वै तदिति तस्माद्यज्ञवास्तुलाभ्यवेत् गुंसो ब्रवीत् यज्ञे मा भजातते पशूनाभिमग्गस्य इति तस्मादेनं मन्थिनः सग्गस्साममजुहोत्ततो वै तस्य रुद्रः पशूनाभ्यमन्यत यत्रैतमेवं विद्वान् मन्थिनः सग्गुस्रावं जुहोति रुद्रः पशूनभिमन्यते जुष्टो वाचो भूया सञ्जुष्टो वाचस्पतये देवि वाक् यद्वाचो मधुमत्तस्मिन्माधा स्वाहा सरस्वत्यै ऋचास्त्वमघं समर्थय गायत्रेण रथन्तरम् बृहद्गायत्रवर्तनी यस्ते द्रप्सस्कन्दति यस्ते अगुंशुर्बाहुच्युतोऽधिगणयोरुपस्तात् अध्वर्योर्वापरयस्ते पवित्रात् स्वाहा कृतमिन्द्राय तञ्जुहोमि यो द्रप्सो अगुंशुः पतितः पृथिव्यां परिवा पुरोडाशात् करम्भात् भाना सोमान् मन्थिन इन्द्र शुक्रात् स्वाहा कृतमिन्द्राय तञ्जुहोमि यस्ते द्रप्सो मधुमागुम् इन्द्रियावान् स्वाहा कृतः पुनरप्येति देवान् दिवः पृथिव्याः पर्यन्तरिक्षात् स्वाहा कृतमिन्द्राय तञ्जुहोमि अध्वर्युर्वा ऋत्विजां प्रथमो युज्यते तेन स्तोमो योक्तव्यैत्याहुर्वाग्रेगाग्रहे त्रिजुगा देवेभ्यो यशो मयि दधति प्राणान् पशुषु प्रजां मयि द्वेदमाने चेत्याहमाचमेव युनक्ति वास्तु वा एतद्यज्ञस्य क्रियते यद्ग्रहान् गृहीत्वा बहिष्पवमानगो सर्पन्ति परान् चोहीन्ति पराजेभिस्तुवते वैष्णव्यर्चा पुनरेत्योपतिष्ठते यज्ञो वै विष्णुर्यज्ञमेवाकर्मिष्णो त्वन्नो अन्तमः शर्म यच्छसहञ्च प्रदेधारामधुश्रुत उत्सन्दुकृते अक्षितमित्याह यदेवास्तशयानस्योपशुष्यति तु देवास्यैवेनाप्यायते अग्निना रयिमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् गोमागुमग्ने विमागुम अश्वे यज्ञोऽनुवत्सखा सतमिदप्रभृष्यः इडावागो एषो असुर प्रजावान् दीर्घो हे प्रजभद्रः सभावान् आप्यायस्व सन्ते यत्वष्टारमग्र्यं विश्वरूपमुपह्वये अस्माकमस्तु केवलः तन्नस्त्वरेपमधमोजयित्नु देवत्वष्टर्विरराणस्य स्वा यतो वीरः कर्मण्यः सुदक्षो युक्तग्रावाजायते देवकामः शिवस्त्वष्टरिहागहि विभुः पोष उदत्मना यज्ञे यज्ञेन उदवा
विषङ्गरूपस्वभरोमयोधा सृष्टिवीरो जायते देवकामः प्रजान्विष्यतु नाभिभस्मे तथा देवानामप्येतुबाधः प्रणो देव्यानो दिवः पीपिवागो सहोदरस्वतस्तनय्यो विश्वदर्शदः दुक्षीमहि प्रजामिषम् एते सरस्व ऊर्मयो मधुमन्दो घृतश्च्युतः तेषान्ते सुम्नमीमहे यस्य व्रतम् पशवो यन्ति सर्वे यस्य व्रतमुपतिष्ठन्त आपः यस्य व्रते पुष्टिपतिर्निविष्टस्तगो सरस्वन्तमवसेहुवेम दिव्यगो सुपर्णम् वयसम् बृहन्तमपाम् गर्भम् वृषभमोषधीनाम् अभिपतो वृष्ट्या तर्पयन्तन्तगो सरस्वन्तमवसेहुवेम सिनीवालि पृथुष्टुकेया देवानामसि स्वसा जुषस्व हव्यमाहुतम् प्रजान् देवि दिदिढ्यिनः यासुपाणिस्वङ्गुरिः सुषोमा बहुसूवरी तस्यै विश्वत्न्यै हविस्सिनी वाल्यै जुहोदना इन्द्रम् वो विश्वतस्परेन्द्रम् नरः असितवर्णा हरयस्सु पर्णामि होमसानादिवमुत्पतन्ति तावव्रत्रान् ससनानि कृत्वा पृथिवी घृतैर्यज्यते हिरण्यकेशो रजसो विसारे हृद्धुनिर्वाद इव ध्रजीमान् शुचिभ्राजा उषसो न वेदा यशस्वतीरपस्यवो न सत्याः आते सुपर्णा अमिनन्त एवये कृष्णो नो नाम वृषभो यतीदम् शिवाभिर्नस्मयमानाभिरागात् पतन्ति निहस्तनयन्त्यभ्रा वाश्रेव विद्युन्मिमादिवत्सन्न मातासि शक्ति यदेषाम् वृष्टिरसर्जे पर्वतश्चिन्महि वृद्धोऽपि भाय दिवश्चित्सानुरेजतस्मनेव यत्क्रीडथमरुतवृष्टिमन्त आप इव सध्रियम् चोधवध्वे अभिक्रन्दस्तनय गर्भमाधाहुतन्वता परिदीया रथेन धृतिकोसकर्ष विजितन्यञ्जकोसमा भवन्तोद्वतानि पादाः त्वन्द्याचिदच्युताग्ने पशुर्णयवसे धामाहयत्ते अजरवना वृश्चन्ति शिक्वसः अग्ने भूरि निरवजातवेदो देवस्वधावो मृतस्य धामा याश्च मायामायिनाम् विश्वमिन्वते पूर्वे सन्दधुः पृष्ठबन्धो दिवो नो वृष्टिर्मरुतोरले ध्वम् प्रपिन्वत वृष्णो अश्वस्य धाराः अर्वाङ्गेतेन स्तनयित्नुने ह्यपो निषिञ्चन्नसुरः पितानः पिन्वन्त्यपो मरुतः सुदानवः पयो घृतवद्विदधे श्वाभुवः अत्यन्नमिहे विनयन्ति वाजिनमुत्सन्दुहन्ति स्तनयन्तमक्षितम् उदप्रुतो मरुतस्तागूयर्तवृष्टिम् ये विश्वे मरुतो जनन्ति क्रोशादिगर्दा कन्येव तुन्नापेरुन्तुम् जानावत्येव जाया घृतेन द्यावा पृथिवी मधुना समक्षतपयस्वते कृणताप ओषधीः ऊर्जम् च तत्र पिन्वम् च पिन्वथ यत्र नरो मरुतः सिञ्चता मधु उदुत्यम् चित्रम् और्भृगुवच्छुचिमप्नवानवदाहुवे अग्निगोसमुद्रवासम् आसवगोसभितुर्यथा भगस्येव भुजिगोहुवे अग्निगोसमुद्रवासम् हुवेवादस्वरम् कविम् पर्जन्यक्रान्त्यगोसः अग्निगोसमुद्रवासम् ॐ साङ्ग्रहण्येष्ट्या यजते इमाम् जनता गोसङ्गृह्णानीति द्वादशारत्नीरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रम् भवति चित्रम् वा एतत्कर्म यदा
విశ్వమేధः సమృద్ధ్యై సహనావవతు సహనో భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై ఓం శాంతి శాంతి శాంతి. హరి ఓం తత్సతు. పరమ పావనమైన మా గురువరేణ్యుల